वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकं पत् सृष्टिभेदं भवत् प्रसादादं भोजयो निरसृजत् किल जीवदेहान् तास्मूनि भूरुहमयाणि तथातिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिरज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा पदार्थविधानस्तेने त्वदीयचरणस्मरणं विशुद्धै तावत् स सर्जमनसासनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पादभक्तिरसिका जगृहन्नवाणि तावत् प्रकोपमुदितं प्रतिरुन्धतोस्य भ्रूमध्यतो जनि मृडो भवदेकदेशः नामानि मे कुरु पदानि च हा त्यादौ रुद किल तेन स रुद्रनामा एकादशाहुयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्द्य दत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृति रुद्रसङ्घसम्पूज्यमाणभुवनत्रयभीतचेदाः मां मा, मा प्रजाः सृज तपश्चर मङ्गलायेत्याचष्ट तं कमलभूर्भवदीरिदात्मा तस्याध सर्गरसिगस्य मरीचिरत्रिस्तत्रागिराः क्रतुमुनि पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदन्घ्रिदासः धर्मादिकानभिसृजन्नध कर्दमं च वाणीं विधाय विधिरं सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैरुद्बोधितश्च विररामतमो विमुञ्जन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाचदुरानो पुत्रेषु तेषु विनिधाय सर्गवृद्धिमप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमध देहमजो विभज्य स्त्री पुंस भावमभजन्मनुतत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयं स्तुं गोविन्दमारुदपुरेश निरुन्धिरोगान्